गोदा चतुश्लोकी। नित्या भूषा निगमशिरसां निस्समो तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुको माल्यरत्नैः सूक्त्या यस्याः श्रुतिसुभगया सुप्रभाता धरित्री सैषा देवी सकलजननी सिञ्चतां मामपाङ्गैः। माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेत्यतिशेखरः प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनयास्त्वदुक्तिसरसस्तन्येन संवर्धितः गोदादेवी कथं त्वमन्यसुलभा साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मना प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणम् सर्वेषां प्रकटं विधातुमनिशं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियाम् अनुपमाम् आसेचनं चक्षुषोः आनन्दस्य परम्परामनुगुणाम् आरामशैलेशितुः तद्दोर्मध्यकिरीटकोटिघटित स्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवां गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुरजिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृशा किञ्चन त्राण बद्धकङ्कणपाणये विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् श्रीमत्यै विष्णुचित्तार्य मनोनन्दनहेतवे नन्दनन्दनसुन्दर्यै गोदायै नित्यमङ्गलम् कर्कटे पूर्वफल्गुन्यां तुलसीकाननोद्भवा पाण्ड्ये विश्वम्भरां गोदां वन्दे श्रीरङ्गनायकी।